यसे सुमज्जानये विष्णवे ददासते यो जातमस्य महतो महिप्रवातो गर्भगं हविषा विवर्तना आस्य जानन्तो नाम जित्विवक्तना प्रहत्ते विष्णो सुमतिं भजामहे इमा धानाघृतस्नवः हरि इहोपवक्षतः दृशते वडप्सुषते वड्वनशते वड्वरिषते वत्सवर्विदेवतो ये देवा देवानां यज्ञया यज्ञयानागं संवत्सरेणमुपभागमासते अहतादो हविषो यज्ञे अस्मिन् स्वयं जहध्वं मुधनो घृतस्य ये देवा देवेष्वधिदेवत्वमायनो ये ब्रह्मणः पुर एतारो अस्या एभ्यो नर्ते भवते धाम किञ्चन न ते दिवो न पृथिव्या अधिष्ठिषु प्राणदा अपानदा व्यानदास्यक्षुर्दा वर्चोदा वरिवोधाः अन्यन्ते अस्मत्तबन्धहेदयः पावको अस्मभ्यगं शिवो भव अग्निस्तिग्मेन शोचिषा यगं षद्विश्वं यत्रिणम् अग्निर्नो वगंसते ह्रियं सैनानीकेन सुविदत्रो अस्मे ज्येष्ठा देवागम् आजज्येष्ठः स्वस्ति अदब्धो गोपा उदनः परस्मा अग्ने द्युमदरे वद्यतेः ॐ अग्नेयं यज्ञमधरं विश्वतः परिभूरसि स देवेश गच्छति सोमयास्ते मयो भव ओदयः सन्ति दाशुषे ताभिर्नो विता भव अग्निर्मूर्धा भवः त्वन्नः सोमया ते धामानि तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अजित्ते यच्युग्रमादेव्ये जने धेनेर्दक्षेः प्रभूते पूरुषत्वता देवेषु सविधर्मानुशेषत्वन्नो अत्र सुपदातनाकसः चोदयित्री सून्द्रतानां चेतन्ते सुमथेनां यं दधे सरस्वती पादवे कन्या चित्राजः सरस्वती वीरपत्नी दयन्धात् गणाभिरच्छद्रगं शरणगं सजोषा दुराधर्षं गृह्णते शर्मयगं शतु पूषागा अन्नेदनः पूषा रक्षत्वर्वतः पूषा वाजगं शतोनुदनः शुक्रन्ते अन्यद्यजदन्ते अन्यद्विषरूपे अहनेद्यौरिवासे विश्वाहिमाया अवसस्वधावो भद्राते पोषन्यहरातिरस्तु ते वर्धन्तस्वतवसो महित्वनानाकं तस्थरशक्रिरेषदः विष्णुर्यद्धा भद्वर्षदं वधत्स्यतं वयो असेधन्नतिबर्हिष प्रिये प्रचित्रभर्गं गृह्णते दुराय मारुतायस्वदवसे भरध्वं ये सहागुंस सहसा सहन्ते रेजते अग्ने पृथिवीमकेभ्यः विश्वे देवाः ध्यावानः पृथिवीमगं क्षेत्रभज्यति विस्पृशम् यज्ञं देवेषु यच्छताम् प्रपूर्वजे पितरा नव्यसेभिर्घेर्भिः कृणध्वगं सदने अर्तस्य आनो द्यावा पृथिवी देव्येन जनेन जातं वहिवां वरोधम् अग्निगुस्तोमेन बोधय समिधानो अमर्त्यं हव्या देवेषु नो दधतु सह व्यवाडमर्त्य औषिक्तो दश्यनो हितः अग्निर्धिया सुमुन्वते षण्णो भवन्तु वाजे वाजे आशिष्युषा नो वृषभो न युग्मो घनाघनः शोभनस्य रशनीनां सङ्क्रन्दनो निमिष एकवीरश्शतकंसेन अजयत्साकमिन्द्रः सङ्क्रन्दनेन निमिषेन जिष्णुना युत्कारेण दुस्त्यवनेन धृष्णुना तदिन्द्रेण जयदत्सह ध्वं यथो नरः इषो हस्तेन वृष्णा स इष अस्ति सरिसंज्ञभिर्वसे सुस्रष्टा स युध इन्द्रो घनेन सगं सोमपापाह सिद्ध्योर्धधन्वा प्रतिहिताभिरस्ता
बृहस्पते परिदीयार्थेन रक्षोहामित्रागम् अपबाधमानः प्रवञ्जन् सेनाः पुर्वृणो यथा जयन्नस्माकमेध्यवितारथानां गोत्रभिदं गोविदं वज्रबाहं जयन्तमज्मप्रवर्णन्तमोजसा यमगं स जाता अनुवीरयध्वा मिन्द्रगं सखायो नुसगं रभध्वं बलविज्ञाय स्थविरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिसत्वा सहोजाजैत्रमिन्द्ररथमादिष्ठगोविदो अभिगोत्राणि सहसा गाहमानो धायो वीरशतमन्यरिन्द्रः दस्यवनः प्रदनाशादयुध्योऽस्माकं सेनावदप्रयत्सो इन्द्र आसां नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतेनां जयन्तेनां वरदायन्त्वग्रे इन्द्रस्य वृष्णोवर्णस्य राज्ञ आदित्यानां वरदागुं शर्ध उग्रं महामनसां भुवनस्यवानां घोषो देवानां जयतामुदस्थाद अस्माकमिन्द्रस्वमृते ध्वजेष्वस्माकं या यशवस्ताजयन्तु अस्माकं वीरा उत्तरे भवन्वस्मानुदेवा अवताहवेषु उद्धर्षयमघवन्नाजिधां यत्सत्त्वनां मामकानां महागंसे उत्वृत्रहणवाजिनां वाजिनां युत्रथानां जयतामेतघोषः अपप्रेतजयता नरस्थिरावः सन्तु बाहवः इन्द्रो वः शर्म यच्छत्वनाधृष्या यथा सथा अवसृष्टा परापदशरव्ये ब्रह्मशगुंसिता गच्छामित्रान् प्रपिशमैषां किञ्चनोच्छितः वर्मानुते वर्मभिस्थादयामि सोमस्वा राजामृतेनाभिवस्ताम् हुरोर्वरीयो वरेवस्ते अस्तु जयन्तन् त्वामनुमदन्तु देवाः यत्र बाणाः सम्पदन्ति कुमारा विशिखा इव इन्द्रो नस्तत्र वृत्रः विश्वाः शर्म यच्छतु ॐ पुनर्नो देव्यदि स्पृणोतु पुनर्वसो नः पुनरेतां यज्ञं पुनर्नो देवा अभयन्तु सर्वे पुनः पुनर्वो हविषा यजामः एवा न देव्यदितिरनर्वा विश्वस्य भद्रे जगतः प्रतिष्ठा पुनर्वसो हविषा वर्धयन्ते अग्नेयं यज्ञमधरं विश्वतः परिभूर्षि ॐ उभावामिन्द्राग्ने आहुमध्या उभाराजसः सहमादयध्ये उभाधातारा विशागुं व्रजेनामुभावाजस्य सातये हुवेवाम् अश्रभगं हि भूरिदावत्तरावां विजामादुर्दवाघास्यालाद अथा सोमस्य प्रयतीयमभ्या इन्द्राग्ने स्तोमं जनयामि नव्यम् इन्द्राग्नेन वदं परोधासपत्नेरथोनुतं साकमेकेन कर्मणा शशन्नस्तोमन्नवजातमध्येन्द्राग्ने वृत्रः नाजुषेथाम् उभाहि वागं सहवाजो हवेमि तावाजगं सद्य उशतेथेष्ठा वयमुत्वा पथस्पथे रथन्नवाससाधये धिये पोषन्न यज्महे पथस्पथः परपदं वधस्या कामेन कृतो अभ्यानडर्गं स नो राजश्चरदश्चन्द्राग्राधयन्धयगं शेषधाधिप्रपूषा क्षेत्रस्य पदिना भयगुं हितेने भजयामसि गामश्वं भोष इत्नवासनो मृडाति दृशे क्षेत्रस्य पदे मधुमन्तमूर्मं धेनुरिवा पयो अस्मासु धक्ष्वा मधुश्चदं घृतमिव सपोतमृतस्य नः पदयो मृडयन्तु अग्नेन युसुपथाराये अस्मान्
विश्वानि देवभजनानि विद्वान् युयोध्यस्मज्जहरानमेनो भूयिष्ठान्तेनमभुक्तिं विधेमाम् आदेवानामपि पन्थामगन्म यच्छक्नवामतदनुप्रवोढम् अग्निर्विद्वान् स यजात् सेतुहोतासो अध्वरान् स ऋतून् कल्पयाति यत्त्वाहिष्ठन्तदग्नये बृहदर्च विभावसो महिषी भत्वद्रयिस्तद्वाजा उतीरते अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरुदे दुर्गानि विश्वा भूष्य पृथ्वी बहुलान उर्वे भवातोकाय तनयाय संयोः त्वमग्ने वर्धपासि देव आमर्त्येष्वा त्वं यज्ञेष्वीड्यः यद्वा वयं प्रविनावव्रतानि विदुषां देवा अविदुष्टरासः अग्निष्टद्विश्वमावृणादि विद्वान् येभिर्देवागं रजभिः कल्पयाति वाजो नः सप्त प्रजुजस्रस्रो वापरावतः वाजो नो विश्वैर्देवैर्धनसाता विहावतु विश्वे अद्य मरुतो विश्व ऊते विश्वे भवन्भग्नयः समिद्धाः विश्वे नो देवा अवसागमन्तो विश्वमस्तद्रविणं वाजो अस्मे वाजश्च प्रसवन् देवा रथैर्याता हिरण्ययैः अग्निरिन्द्रो बृहस्पतिर्मरुधः सोमपेतये वाजे वाजे वद वाजिनो नोधनेषु विप्रा अमृता अर्थज्ञाः अस्य मध्वः प्रभृतमादय त्वं धृप्ता जातपथिभिर्देवयानैः वाजः पुरस्तादुतमध्यतो नो वाजो देवागं ऋतुभिः कल्पयाति वाजस्य प्रसवो नन्नमीति विश्वा आशा वाजपतिर्भवेयम् पयः पृथिव्यां पय ओषधीषु पयो दिव्यन्तरिक्षे पयोधां पयस्वतेः प्रदिशः सन्तमह्यं सम्मासृजामि पयसा घृतेन सम्मासृजां यप ओषधीभिः सोऽहं वाचकं सनेयमग्ने नक्तोषा सा समन्नसा विरूपे धापयेते शिशुमेकुगं शमीची क्षामारुक्मो अन्तर्विभासि देवा अग्निन्धारयन्द्रविनोदाः समुद्रोऽसि नभस्मानार्द्रदानश्यम्भोर्मयो भो रभिमा वाहि स्वाहा मारुतोऽसि मरुतां घनश्यम्भोर्मयो भो रभिमा वाहि स्वाहा वस्यरसदवस्वान् शम्भोर्मयो भोरभिमा वाहि स्वाहा या जाता ओषधयो देवेभ्यस्त्रयकुम्भुरा वन्दामि बभ्रो नामहगुं शतं धामानि सप्त च शतं वो अम्बधामानि सहस्रमुतभोरहः अथा शतक्रत्वो यो इमं मे अघतं कृता पुष्पावतेः प्रसोवतेः फलनीरफला उत अश्वा इव सजत्वरेर्वेरधः पार इष्णवः ओषधेरिति मातरस्तत्त्वो देवेर्भब्रुवे रपागं सविघ्नतेर्तपश्चादयमानाः अश्वत्थेवो निषदनं भर्नेवो वसतिः कृता गोभाज इत्किलासथा यत्सनवधपूरुषं यदहं भाजयन्निमा ओषधीरु अस्त आदधे आत्मा यक्ष्मस्य नश्यति भुराजीवगृभो यथा यदोषधयः सङ्गच्छन्धे राजानः समिधा विवा विप्रस्य उच्यते भिषग्रक्षोहामीव चातनः निष्कृतिर्नाम वो माताथायो यज्ञस्थसङ्कृतिः सराः पदत्रिणी स्थनयधामयति निष्कृता अन्यावो अन्यामभत्वन्यान्यस्या उपावता ताः सर्वा ओषधयः संविधाना इदं मे प्रावधावतः
उच्छुष्मा ओषधीनां गावो गोष्ठादिवेरते धनगुंशनस्यन्ते नामात्मानं तव पूरुषा अधिविश्वाः परिष्ठास्तेन इव व्रजमक्रमः ओषधयः प्राचच्यौर्वियत्किञ्चदनुभागं प्रभः यास्त आतस्थुरात्मानं या आविविशः परः परः तास्ते यक्ष्मं विपाधन्तामुग्रो मध्यमशेरिवा साकं यक्ष्मप्रपदस्येनेन किकिधीविना साकं वातस्य ध्रात्स्या साकन्नस्य निहागया अश्वापतेकं सोमपते मूर्जयन्ते मुदोजसम् आवित्स्य सर्वा ओषधेरस्मा अरिष्टदाधये याः फलनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूदास्तानो पुञ्जन्त्वगंहसः या ओषधयः सोमराज्ञेः प्रविष्टाः पृथिवीमनो तासां त्वमस्य तमा प्रणो जीवातु वेसुवा अवपदन्तेरवदन्ति व ओषधयः परे यञ्जेवमश्नवामहेन शरिष्याति पूरुषः याश्चेदमुपशन्वन्ते याश्च दूरं परागताः इह सङ्गत्यताः सर्वा अस्मै सन्दत्तभेषजं मा वोरशक्षिनिताजिस्मे चाहङ्खनामिव विपच्यदश्मदस्माकं सर्वमस्मनाधरम् ओषधयः संवदन्ते सोमेन सह राज्ञा यस्मै घरोति ब्राह्मणस्त्वगं राजन् भारयामसे दिवस्परि प्रथमं जिग्ने अग्निरस्मद्वितीयं परिजातवेदाः तृतीयमप्सन्द्रमणा अजस्रमिन्धान एनं जरते स्वाधेः विद्माते अग्ने त्रेधा त्रयानि विद्माते सत्मा बिभ्रदुम्बुरुत्रा विद्माते नाम परमं गुहायद्विद्वादमुत्सं यत आजगन्था समुद्रे त्वान्द्रमण अप्स्वन्दरं नृचक्षा ईधे दिवो अग्न ओधन्नो तृतीये त्वाजरदस्थिवागं समृतस्य यो नो महिषा अहिन्वन्न अक्रन्ददग्नस्तनयन्निपत्योः क्षामारेर्हद्वेरथस्य मञ्जन् सज्जो जिज्ञानो विहिमिद्धो अक्षधारोदसे भानुनाभात्यन्तः हुषिक्पावको अरुदस्य मेधा मर्त्येष्वग्निरमृतो निधाये इयत्यथो ममर्षं परब्रदुच्छुक्रेण शोचिषाध्यामि रक्षतो विश्वस्य केतुर्भुवनस्य गर्भा आरोदसी अपूर्णाध्यायमानः वेदं जदित्रमभिनत्मरायं जनाय धग्निमयजन्तपञ्चा श्रीनामुदारोधर्णो रयीनां मनीषाणां प्रार्पणः सोमगोपाः वसोऽसो नः सहसो अप्सुराधा विभात्यग्र उषसामिधानः एस्ते अद्य घृणवद्भद्रशोचे भोपं देवघृतवन्तमग्ने प्रदन्नजप्रधरां वस्यो अच्छाभिद्यन्नं देवभक्तं यविष्ठा आतम्भजशोश्रवशेष्वग्न उक्था आभजस्यमाने प्रियः सूर्ये प्रियो अग्नाभवात् युज्यातेन भिनधनुज्जनित्वेः त्वामग्ने यजमाना अनुज्योन् विश्वावसो निदधिरेवार्याणि त्वया सह द्रविणमिच्छमाना व्रजङ्गोमन्ता मुषिषो विवव्रुः दृशानो रुक्म अर्व्याव्यज्यो धर्मर्षमायुश्रिये रुचानः अग्निरमृतो अभवत्वयोभिर्यजेनं यो रजनयत्सुरेताः आयदृशे नृपदन्तेजा आनच्छतिरेशो निधिक्तं द्यौरभिके अग्निश्रद्धमनभग्यं यवानग्गस्वादयञ्जनयत्सोदयच्च त्वमग्ने रुद्रो असुरो महोदिवस्त्वगुं श्रद्धो मारुतं वृक्ष ईशिषे
त्वं वातेरऋणेर्याजजङ्घयस्त्वं भूषा विधतः पाशिनुत्मना आवो राजानमध्वरस्य रुद्रगुं होतारगुं सत्ययजुगुं रोदस्य अग्निं पुरातनयुत्नोर्जित्ताधिरण्यरूपमवसे कृणध्वम् अग्निर्होता निशशादाजिजेयानुपस्थे मातुः सुरभा उलोके युवा कविः पुरनिष्ठरता वा धर्ता कृष्टीनामुतमध्य इद्धः साध्वे मकरन्धेव वेदन्नो अद्य यज्ञस्य जुह्वा मविदामगुह्याम् स आयुरागात् सुरभिर्वसानो भद्रामकरन्धेव वेदन्नो अद्य अक्रन्ददग्निस्तनयन्निवद्योः क्षामारेरहद्वीरधस्य मञ्जन् सज्जो यज्ञानो विहिमिद्धो अक्षदारोदसी भानुनाभात्यन्तः त्वेवशो निपर्वणेकहोदर्धोषावस्तोरेरिरे यज्ञेयासः क्षामेव विश्वाभुवनानि यस्मिन् सगुंसो भगानि दधिरे पावके तुभ्यन्ता अङ्गिरस्तमविश्वास्वक्षतयः पृथक् अग्ने कामाय ये मिरे अस्यापदं काममग्ने तुभोत्यस्यामर्यगुं रजवस्व वीरम् अस्यामवाजमभिभाजयन्तो अस्यामद्यं नमजराचरन्ते श्रेष्ठं यविष्टभारताग्नेऽद्यमन्तमाभरा वसो परस्परः गुंह्रयं शस्विधानस्तन्यतो रोचनस्था अजरेभिर्नानदद्भिर्यविष्टः यः पावकः पुरतमः पुरो निपृथोऽन्यग्निरनुयाति भर्वन्नो आयुष्टे विश्वतो तथदयमग्निर्वरेण्यः पुनस्ते प्राण आयितपरायुक्ष्मकुं सुवामिते आयुर्दाग्नेः विशोजुषाणो घृतप्रतीको घृतयो निरेधि घृतं भेत्वा मधुचारगव्यं पितेव पुत्रा मभिरक्षताधिमं तस्मै ते प्रतिहर्यते जातवेदो विचर्षणे अग्ने जनामजुष्ठितं दिवस्परिप्रथमं यज्ञे अग्निरस्मद्विजय्यं परिजातवेदाः तृतीयमतृनमनाजस्त्रमिन्धान एनं जरते स्वाधीः शुचिः पावगवन्योऽग्ने बृहद्विरोचसे त्वं घृतेभिराहुतः दृशानो ऋक्मरुव्याव्यद्यो धर्मर्षमायश्रयेरुषानः अग्निरमृतो अभवद्वयोभिर्यदेनं ज्योर्जनयत्सुरेताः आयदृशे नृपतिं तेजा आनुच्छितिरेषो निषिक्तं ज्योरभिगे अग्निश्रद्धमनवद्यं यवानग्गस्वादयं जनयत्सोदयच्छ स तेजेयसा मनसा त्वोत असशिक्षस्वभत्यस्य शिक्षोः अग्नेरायो नृतमस्य प्रभूतो भूयामते सुष्ठुतयश्च वस्वः अग्ने सहन्तमाभरद्युम्नस्य प्रासहारयं विश्वायुश्चर्षणी रभ्यासा वाचेषु सा सहतो तमग्ने पृतनासह गुंरयगुं सहस्व आभरा त्वगं हि सत्योद्भुतो धाता वाजस्य गोमदः उक्षान्नाय वशान्नाय सोमपृष्ठाय वेधसे स्तोमैर्विधेमाग्नये वत्माहिषो नो अस्यत्मशद्वाशिग्रे अग्निर्जनुषाज्मान्नं सत्वन्न ऊर्जस न ऊर्जं धाराजे वजेर्वृगेक्ष्येष्यन्तः अग्न आयुगुं सपवस आशुमोर्जमिषञ्जनः हारे बाधुस्वदुच्छुनाम् अग्ने पवस्वस्वपा अस्मे वर्चस्व वीर्यं तथत्पोषकं ह्रियं मयि अग्ने पावकरोजिषा मन्द्रया देवजिह्वया आदेवान् वक्ष्ययक्षिषा सजिः पावकदीन्वोऽग्ने देवागुं ह्यविहावः उपयज्ञगुं हविश्चनः अग्निश्चव्रतमश्रुचर्विप्रस्तुतिः कविः शुचिरोचत आहूतः उदग्ने शुशयस्तव शुक्राभ्राजन्त एरते तव ज्योतिर्गश्चर्चयः भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुस्तवागुंसस्तनूभिः व्यशेम देवहितं यदायुः
स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नष्टार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ धोरसधोर्वधोर्वन्दं धोर्वदञ्योऽस्मान् धोर्वते तन्धोर्वयं वयं धूर्वामस्त्वं देवानामसे वनस्पत्यैर्भेदव्येरानागन्धेषजं यतः आघ्रेय सर्वदेवानां धूपोऽयं बृहर्यतां यत्परुषं यदधुः कतथा व्यकिल्पयन् मुखं किमस्य गौबाहु कावूरोबाधावत्स्येते ॐ अग्निन्दोदं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुकृतम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ दृषदेवडप्सुषदेवडवरसदेवडवरहसदेवत्सुवर्वदेवतो ये देवा देवानां यज्ञया यज्ञया नागं संवत्सरेण पुपभागमासते अहुतादो हविषो यज्ञे अस्मिन् स्वयं जहध्वं मुधनो कृतस्य ये देवा देवेष्वधदेवत्वमायनो ये ब्रह्मणः पुर एतारो अस्य येभ्यो नर्ते भवते धाम किञ्चन दते दिवो न पृथिव्या अधिष्णुषु प्राणदा अपानदा व्यानदास्य क्षर्ता वर्चोधा वरिवोधाः अन्यन्ते अस्मत्तपन्तहेतयः पावको अस्मभ्यगुं शिवो भव अग्निस्तिग्मेन शोचिषा युगं षद्विश्वं नित्रिणम् अग्निर्नो वगुंसतेर्हयं सैनानीकेन सुविदुत्रो अस्मे यष्टा देवागम् आयुजिष्ठः स्वस्ति अदब्धो गोपा उत नः परस्पाग्ने द्युमदतरेव दिदेः ॐ नमो नारायणाय इदं विष्णुर्वृषक्रमे त्रेधा निदधेपदुं समूढमस्य पागं सुरे प्रदद्विष्णस्तपते वीर्याय भृगोणभीमः कुचरो गिरिष्टाः यस्योर्षत्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि सर्वाः तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवेव शिक्षरातुतं तद्विप्रासो विपुञ्जवो जागृवां च समिन्धते विष्णोर्यत्परमं पदं पर्याप्यानन्दरायाय सर्वस्तोमोतिरात्र उत्तममहर्भवति सर्वस्याप्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयते आपदामुपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः हनुमत्सीतारामलक्ष्मणभरतशत्रुघ्नपरिवारसमेत रामचन्द्रमूर्तिस्वामि परब्रह्मणे नमो नमः। जय श्रीराम जय श्रीराम।
हिरण्यपात्रं मधोः पूर्णं दधाति मधो योषानीति एकदा ब्रह्मणोपहरति एकदेव यजमान आयुश्चेतो ददाति सम्राजं च विराजं चापि श्रीर्यासनो गृहे लक्ष्मीराष्ट्रस्य या मुखे दय्यामासुगुं सृजामसि जय श्रीराम जय श्रीराम जय श्रीराम। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम आवह जातवेदो लक्ष्मीपदपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां अस्तिनादिप्रबोधिनीं श्रियं देवे बपह्वये श्रीर्मा देवे जशताम् कांसोऽस्मितां हिरण्यप्राकारामाद्रां ज्वलन्तीं धृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहो बह्वये श्रियं चन्द्रां प्रभाषां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुधारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य धां तां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायास्य बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुप्तिभाषामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमर्थं च सर्वान् निर्नुत मे गृहात् गन्धद्वारां दुराधुर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामिह बह्वये श्रियं श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनसः काममागोचं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयधां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं भाषय मे कुले मातरं पद्ममालिनीम् आपसृशन्तस्निग्धानि चिक्लेतवस मे गृहे निच देवीं मातरं श्रियं भाषय मे कुले आद्रां किरणीं मिष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो भवावः आद्रां किरणीं मिष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो भवावः तां आवह जातवेदो लक्ष्मीपदपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्मान् विन्देयं पुरुषानहम् यस्य जः प्रियतो भूत्वा जुहुयादाज्यमन्वहम् श्रियः पञ्चदशज्जञ्ज श्रीकामः सततं जपेत् आनन्दः कर्दमश्चैवसि क्लीद इति विश्रुताः रषयस्ते त्रयः पुत्राः स्वयं श्रीरेव देवता पद्मानने पद्म ऊरू पद्माक्षी पद्मसम्भवे त्वं मां भजस्य पद्माक्षी येन सौख्यं लभाम्यहम् अस्वदाय च गोदाये धनधाये महाधने धनं मे जुषतां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्त्यस्त्वाजा विगोरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीर्बभास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वर्णं धनमश्नुते
वैनतेज सोमं पिब पिबदवृत्रः सोमं धनस्य सोमिनो मह्यं दधातु सोमिनि न क्रोधो न समात्सर्यं न लोभो न स्वभावदिः भवन्तकृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्त ते विभावरिदिवोभ्रस्य विद्युतः रोहन्त सर्वबीजान्यवब्रह्मद्विषोदिः पद्मप्रिये पद्मने पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि संनिधत्स्व या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्तोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापता हे मुकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदेवाङ्गुरां श्रीमन्मन्दगणाक्षलब्धब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीः सरस्वती श्रीरलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा पराङ्कुशोपाशमभेदपुत्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तुते श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं श्रीमहालक्ष्म्यै नमो नमः महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ शान्तिः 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 ॐ सहना भवतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ माग्नेवर्च विहवे स्वस्तु वयं द्वेन्धानास्तनवं पुषेम मह्यन्नमुन्दां प्रजशस्तदस्रस्त्वयाध्यक्षेण पृतनाजयेम मम देवा विहवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः ममान्तरिक्षमरलोकमश्च मह्यं वातः पवतां कामे अस्मिन् मयि देवा द्रविणमायजन्धां मय्यासेरश्च मयि देवहूतिः देव्या होतारावनिषन्तपूर्वे रिष्टास्यामतनुवासवीराः मह्यं यजन्त मम यानि हव्याकूतः सत्या येनो मानिकां गतमच्चनाहं विश्वे देवासोऽधिवोचता मे देवीश्वरर्वेरणः कृणोतु विश्वे देवासहेवेरयध्वं माहास्महे प्रजयामातनोभिर्मारथा अग्निरमन्यं प्रतिदुं परस्तादब्धो गोपाः परिमाहिनस्त्वं प्रत्यञ्चो इन्दुनिगतः पुनस्ते प्रभुधा विनेशतो धाता धातॄणां भुवनस्य यस्पतिर्देवगं सवितारमभिमादिशाहम् इमं यज्ञमश्विनोभा बृहस्पतिर्देवाः पान्तु यजमानन्यर्थात् रुव्यचा नो महिषः शर्म यगं सदस्मिन् हवे पुरोहोतः पुरुक्षो स नः प्रजायै हरयस्वमृडयेन्द्रमानो रीरुषो मापराधाः येन स्तपत्ना अपदे भवन्विन्द्राग्निभ्यः मवबाधामहेतान् वसुवो रुद्रा आदित्या परस्पृशम्मोग्रञ्चेत्तारा अधिराजमग्रन्न हर्वाञ्चमिन्द्र ममतो हवामहे योगोदिध्यनजितस्वदिद्यः हिमन्नो यज्ञं विहवे जुषस्वास्यकुर्मो हरिवो मेदिनन्त्वा देवीं वाजमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेशमूर्णन्तः
रीरुषोमापराधाः येन सपत्ना अपते भवन्द्विन्द्राग्निभ्यामुपवाधामहेतान् वसुवोहृत्रा आदित्या परस्पृशम्भो कृञ्चेत्तारा पथिराजमकृन् अर्वाञ्जमिन्द्रमुपतो हवामहे योगो जिद्धनजस्वजित्याः वन्नो यज्ञं विहवे जुजस्वास्यगर्भो हरिवो मे जिनन्त्वा जय श्री राम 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 ओम मित्रो शिविरनोसे समहं विश्वैर्देवैः क्षत्रस्य नाभिरसे क्षत्रस्य यो नरसे स्यो नामासेधा शुशसामासेधा मात्वा हि गुंसेद् मामा हि गुंसेद् निशशाधधृतव्रतो वर्णः पस्यास्त्वा साम्राज्याय शुक्रतः देवस्य त्वा सवितः प्रसवे अश्विनोर्बाहुभ्यां पूष्णोस्ताभ्याम् इन्द्रस्येन्द्रियेण श्रिये यशसे बलायाभिषिञ्झामि देवस्य त्वा सवितः प्रसवे अश्विनोर्बाहुभ्यां पूष्णोस्ताभ्याम् इन्द्रस्येन्द्रियेण श्रिये यशसे बलायाभिषिञ्झामि देवस्य त्वा सवितः प्रसवे अश्विनोर्बाहुभ्यां पूष्णोस्ताभ्याम् इन्द्रस्येन्द्रियेण श्रिये यशसे बलायाभिषिञ्झामि हर्यमनं बृहस्पतिमिन्द्रं दानाय चोदया वाचं विष्णगं सरस्वतीगं सवितारं च वाजनं सोमगं राजानं वर्णमग्निवन्वारभामहे आदित्यान् विष्णगं सूर्यं ब्रह्माणं च बृहस्पतिं देवस्य त्वा सवितः प्रसवेश्विनोर्बाहुभ्यां पूष्णोस्ताभ्यागं सरस्वत्ये वाचो जिञ्जरजिन्द्रेणाग्ने स्वा साम्राज्यानाभिषिञ्झामि जय श्रीराम जय श्रीराम जय श्रीराम शुकं शान्तं तत्त्वाजिना शान्तं तन्मे शान्तं शुशुकं संयुतो यौ शान्ता सादित्येन शान्ता सामे शान्ता शुशुकं संयुतो सवीरं शान्तरन्तरं హలో వస్తుంది సార్ సౌండ్ మైక్ ఒకటి లాగి దాన్ని పెట్టే శృతికి
స్వామివారి స్నపన తిరుమంజనం భాగంగా మనోరంజని భక్తి సంగీత పాఠశాల వ్యవస్థాపకురాలు గుడిమెట్ల శారద గారు వాళ్ళ శిష్యబృందం అంతా కూడా రామకీర్తనలు గానం చేస్తారు. స్వామికి అలంకారం అయ్యే వరకు కూడా దయచేసి అందరూ ప్రశాంత చిత్తంతో కీర్తనలు వినవలసిందిగా మీ అందరినీ కోరుకుంటూ, ఈ అవకాశం ఇచ్చినటువంటి ప్రసాద్ గారి దంపతులకి, హిమాంశు ప్రసాద్ గారికి, మిగిలిన కమిటీ సభ్యులందరికీ కూడా మా హృదయపూర్వకంగా ధన్యవాదాలు తెలియజేస్తున్నాం. శ్రీరాముల దివ్య నామ స్మరణ చేయుచున్న చాలు ఘోరమైన తపములను కోరనేటికే మనస. శ్రీరాముల దివ్య నామ స్మరణ చేయుచున్న చాలు ఘోరమైన తపములను కోరనేటికే. తారక శ్రీరామ నామ ధ్యానము చేసిన చాలు వేరు వేరు దైవములను వెదకనేటికే మనస. తారక శ్రీరామ నామ ధ్యానము చేసిన చాలు వేరు వేరు దైవములను వెదకనేటికే మనస. శ్రీరాముల దివ్య నామ స్మరణ చేయుచున్న చాలు ఘోరమైన తపములను కోరనేటికే. అతిథి వచ్చియా కళన్న అన్నమిడినంతే చాలు క్రతువు చేయవలెనని కాంక్షయేటికే మనస. అతిథి వచ్చియా కళన్న
నేరం లేని ఖ్యాతిగని పద కంజయుగమునే ప్రీతిగదలచగ ఖేదముంది దిన ఖ్యాతిగని పద కంజయుగమునే ప్రీతిగదలచగ ఖేదముంది దిన సీతారామ స్వామి నే చేసిన నేరం లేని రంగుగనా 10,000 పురత్నపు టుంగరములు నిన్నడిగి తినా సంగతి బంగరు శాలువ పాగలంగిల్లడిగట్లడిగి తినా చెంగటి భూసుర పుంగవలన్నగ చెవులకు చౌకట్లడిగి తినా మూవల గొలుసులు మూద్యపు సరములు అంగనలకు నిన్నడిగి తినా మూవల గొలుసులు మూద్యపు సరములు అంగనలకు నిన్నడిగి తినా సీతారామ స్వామి నే చేసిన నేరం లేని ప్రేమతో నవరత్నంబులు తాపిన హేమ కిరీటం వడిగి తినా కోమల మగుని మెడలో పుష్పము ధామములిమ్మని అడిగి తినా మోమాటం విడకుండగనీదగు మురుగులు గొలుసులు అడిగి తినా కమలేక్షణమిము సేవించుటకై ఘనముగరమ్మని పిలిచితిగాని కమలేక్షణమిము సేవించుటకై ఘనముగరమ్మని పిలిచితిగాని సీతారామ స్వామి నే చేసిన నేరం లేని తరచుగని పదముల నమరిన సరి గజ్జలు నిన్ను నేనడిగి తినా కరుణారసము పొంగగ గజతురగములిమ్మని నిన్నడిగి తినా పరమాత్ముడని బంగరు శాలువ పైగా పగలేనడిగి తినా స్మర సుందర సురవర సంరక్షణ ధనమిమ్మని నిన్నడిగి తినా స్మర సుందర సురవర సంరక్షణ ధనమిమ్మని నిన్నడిగి తినా సీతారామ స్వామి నే చేసిన నేరం లేని ప్రశస్త భద్రాధీసుడవని నిన్ను ప్రభుత్వమిమ్మని అడిగి తినా దశరథ సుతని చేత ధరించిన దాన కంకణం బడిగి తినా విశదముగాని మేలిమి మొలను వేడుకతో నిన్నడిగి తినా ఏ మరుభూమిని కూచల సేవకు ఎక్కువగా నిన్నడిగి తినా ఏ మరుభూమిని కూచల సేవకు ఎక్కువగా నిన్నడిగి తినా సీతారామ స్వామి నే చేసిన నేరం